द्वादश स्कंदः अथ पंचमोऽध्यायः। फिफ्थ चैप्टर रागम सिंधु भैरवी। श्री शुक उवाच अत्रानुवर्ण्यते भीक्ष्णम् विश्वात्मा भगवान् हरिः यस्य प्रसादजो ब्रह्मा रुद्रः क्रोधसमुद्भवः त्वं तु राजन् मरिष्येति पशुबुद्धिमिमां जहि न जातः प्रागभूतोऽद्य देहवत्त्वं न नक्ष्यसि न भविष्यसि भूता भूत्वा त्वं पुत्रपौत्रादिरूपवान् बीजाङ्कुरवद्देहादैर्य व्यतिरिक्तो यथानिलः यथानलः स्वप्ने यथा शिरश्छेदं पञ्चत्वात्मनस्त्वयं यस्मात् पश्यति देहस्य तत आत्मा ह्यजोमरः घटे भिन्नेत आकाश आकाशस्याद्यथा पुरा एवं देहे मृते जीवः ब्रह्म सम्पद्यते पुनः मनः सृजति वै देहान् गुणान् कर्माणि च आत्मनः तन्मनः सृजते माया ततो जीवस्य संसृतिः स्नेहाधिष्ठानवर्त्यग्निः संयोगो यावदीयते ततो दीपस्य दीपत्वम् एवं देहकृतो भवः रजः सत्त्वतमो वृत्त्या जायते तविनश्यति न तत्रात्मा स्वयं ज्योतिः यो व्यक्ताव्यक्तयो परः आकाश इव च आधारः ध्रुवोऽनन्तोपमस्ततः एवमात्मानमात्मस्थम् आत्मनैवावृषः प्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन न त्वां भक्ष्यति तक्षकः मृत्यवो नौपदक्ष्यन्ते मृत्युना मृत्युमीश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन् आत्मानम् आत्मनि आधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विशाननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथात्मा पृष्टवान् नृप हरेर्विश्वात्मनश्चेष्टा किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादश स्कन्धे ब्रह्मोपदेशो नाम पंचमोऽध्यायः। श्री हरये नमः श्री हरये नमः श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।